पुष्पवान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनौ आयतनवान् भवति एवं वेद अपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनो आयतनवान् भवति वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनो आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असो वै तपन्नपामायतनम् आयतनवान् भवति यो दुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनो आयतनवान् भवति चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनो आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति